वहां भवतां समेषां कृते अद्य मम पक्षतः भारतीय नवसंवत्सरस्य वर्षस्य एवञ्च नवरात्र पर्वणः हार्दिक्यः शुभकामनाः। भवतां समेषां जीवनं उन्नतियुतं स्यात्। भवतां समेषां देहे लक्ष्म्याः वासः स्यात्। भवतां जीवनं मंगलमयं स्यात्। भवतां यशः सर्वदा वर्धेत् इति कामयेऽहम्। आप सभी को भारतीय नव संवत्सर की बहुत सारी शुभकामनाएं। आप सभी का जीवन मंगलमय हो। आप सभी अपने कर्मों को सत्कर्म